ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। नमो हरते भगवते श्रीमते पार्श्वतीर्थंकर द्वादश गण सहिताय पविष्टाय शुक्ल ध्यानाय पवित्राय सर्वाज्ञ स्वयंभुवय शुद्धाय बुद्धाय परमात्माने परम शिवाय त्रिलोकमय व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रिलोक वसंकराय सत्य ज्ञानाय सत्य ब्राह्मण धरणेन्द्र फणामंड मंडिताय श्रावक श्राविकाय प्रमुख चतुर्सर्ग विनाशनाय घाती करम विनाशनाय घाती करम विनाशनाय अपयामाम छिंद छिंदे विंदे विंदे अपयामाम छिंदे छिंदे विंदे विंदे हृदिकामं छिंद छिंदे विंदे विंदे क्रोधं छिंद छिंदे विंदे विंदे सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वाग्निभयं सर्वशत्रुभयं सर्ववेदभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमुखभयं सर्वात्माने सर्वपरम मादे सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्विन्दमारे सर्वक्रूररोगं सर्वनरनारीरोगं सर्वगज्यमारी सर्वार्थमारी नंदनम सर्वभव्यनंदनम सर्वगोकुलानंदनम सर्वगिराम सर्वग्राम नगरम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुख हन हन दह दह पच पच कुट कुट शीघ्र शीघ्र यत् सुखम त्रिलोकेशु व्याधि वसने वर्जिता अभियामं क्षेमे रोगयाम स्वस्ति रस्ति विदेदिनम शिवमस्तु कुल गोत्र धन धान्य सदास्तु चंद्रप्रभा मल्ली वर्धमान पुष्पदंत शीतलनाथ नेमिनाथ मुनि सुव्रतनाथ नेमिनाथ पारसनाथ इत्याभ्यो नमोस्तु भगवान नमोस्तु श्री शांतिरस्तु शिवमस्तु नित्यमरोगरस्तु सर्वोस्तमस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत्र धन धान्य। गौरव जी रजनी जी के अभिषेक जी ज्ञान गुरुकुल के छात्र छात्राएं परिवक्षर एवं औषधि दानम मरीज एवं पशु पक्षी के शीघ्र एवं स्वास्थ्य लाभ हेतु एवं आरोग्य पशम सत्य परिवारस्य एवं अभिदानम परिवारस्य और मय शांतिं कुरु कुरु तुष्टि तुष्टि पुष्टि पुष्टि करोति स्वाहा। शांति निरुद्ध जिने से सशांत दंते शांति निरंतर तपो विवात्यानम शांति कसाय जय मम्मति विप्यमानम शांति शोभ महिमान मुगम प्रभाना संभुजेगानाम प्रतिबालिकानाम यति सामान्य तेजोक्तदानंद देशस्य राष्ट्रस्य करोतु शांति भगवान जिनेन्द्रम करोतु शांति करोतु शांति। जय बोली शांतिनाथ भगवान की जय।